नमस्ते प्रिय प्रेक्षकाः समृद्धि वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। सप्तजनपदेषु अद्य निर्वाचनं। केरले प्रादेशिकप्रशासनाय निर्वाचनस्य अंशतया तिरुवनन्तपुरतः एर्णाकुलपर्यन्तं सप्तजनपदेषु मङ्गलवासरे निर्वाचनं सम्पद्यते। चरणद्वयेन एव प्रादेशिकस्वयंप्रशासनसभा निर्वाचनं भविष्यति। द्वितीयचरणत्वेन इतर सप्तजनपदेषु गुरुवासरे निर्वाचनं भविष्यति। ग्रामप्रदेशेषु 3 मतदानानि करणीयानि। नगरप्रदेशेषु 1 मतदानमेव कर्तव्यम्। प्रभाते 7 सायं 6 पर्यन्तं भवति मतदानप्रक्रिया। भारत दक्षिणाफ्रिका T20 परम्परायै अद्य प्रारम्भः। निकष एकदिनस्पर्धा परम्परायाः परं क्रिकेटे भारत दक्षिणाफ्रिकयोः T20 परम्परायाः प्रथमस्पर्धा ओडिशायां कटक् नगरस्थे बारावती क्रीडाङ्गणे अद्य रात्रौ 7 सम्पद्यते। आहत्य 5 स्पर्धाः सन्ति। सूर्यकुमार यादवो भवति भारतस्य नायकः। निकषपरम्परा दक्षिणाफ्रिकया प्राप्ता, एकदिनपरम्परा तु भारतेन च। धन्यवादः।